राधाङ्घरा वर्णा आत्माने त्र सुहा कंथा वा तव चल श्री स्वामी समरवताक्रिमा ब्रह्मानन्द परमसुखद केवल ज्ञानमूर्ति द्वन्द्वालिता रक्षम् एकम्नित्याम् विमलाम् आप्ष्याम् सारवधि साश्रिभूताम् भावातितं त्रिगुनारहितं साथ, साथ गुरुम् अम्नामि आजं पवित्रं परमं स्नानात् प्रयुज श्री सद्गुरु स्वामी समर्थमारा देवता व्यो नमः घृतस्नानं समर्पयामि घृतस्नानान्तरेण शुद्धो समर्पयामि सकल पूजाते सर्वोच्चार पुष्पं समर्पयामि

श्री सद्गुरु स्वामी समर्थ महाराज देवता व्यो नमः मन्त्रोषार्पयामि श्री सद्गुरु स्वामी समर्थमाहाराज देवताव्यो नमः रात्रा पूर्वाग् नमस्कारं करोमि हरिः ओं तस्य हरि ओं तस्य हरि ओं तत्स